हरे कृष्ण तो आज हम श्री विष्णु पंजर स्तोत्र का पाठ करने जा रहे हैं गरुड़ पुराण का यह श्री हरि और रुद्र का संवाद है विष्णु पंजर स्तोत्र बहुत ही कल्याणकारी है पंजर का अर्थ रक्षक यह विष्णु जी का स्तोत्र हम सबका रक्षक है शत्रुओं पर विजय प्राप्त करने में सफल होता है सुख समृद्धि शांति आरोग्य व्यापार एवं वृद्धि हेतु तथा अमंगल नाश हेतु नित्य सुने या पाठ करें तो आओ भक्तों आपसे यह निवेदन है अगर आप हमारे चैनल पर पहली बार आए हैं तो कृपया चैनल को सब्सक्राइब करें ताकि आप तक नए नए वीडियो पहुंचा सके और हाँ वीडियो लाइक करें शेयर करें तो हम शुरू करें स्तोत्र ॐ हरिर् उवाच प्रवक्ष्याम्यधुना हेतद् वैष्णवं पंजरं शुभं नमो नमस्ते गोविन्द चक्रन गृह्यं सुदर्शनं प्राच्यां रक्षस्व विष्णो हं शरणं गतः गदं कौमोदकीं गृह्य पद्मनाभनमस्तु ते याम्यां रक्षस्व मां विष्णो त्वाम् अहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतिचां रक्ष मां विष्णो त्वाम् अहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्षरक्षमा उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोज्ञ ईशान्यं शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो अग्नेयं यज्ञशूकर चन्द्रसूर्यं समागृह्यं कडगं चान्द्रमस्यं तथा नैरुत्यां मां च रक्षस्व दिव्यमूर्तेनृकेसरिन् वैजयन्ती सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायंव्यां रक्ष मां देव हयग्रीवनमस्तु ते वेनतेयं समारुह्य त्वन्तरिक्षे जनार्दन आं स्वाजित्सदा नमस्ते स्त्वपराजित विशालाक्षं समारुह्य रुक्ष मां त्वं रसातले अकुपारः नमस्तुभ्यं महामीन नमस्तु ते करशीरशाङ्गुलीषु सत्य बाहुपञ्जरम् कृत्वा रक्षस्व मां विष्ण नमस्ते पुरुषोत्तम एतद्युक्तं शङ्कराय वैष्णवं पञ्जरं महात् पुरारक्षार्थमीशां वृषध्वज नाशयामासायेन चामरं महिषासुरम् दानवं रक्तबीजं च अन्यांश्च सुरकण्ठकान् एतज्जपनरो भक्त्या शत्रून् विजयते सदा एतज्जपनरो भक्त्या शत्रून् विजयते सदा इति श्रीगरुडे पुरणखण्डे विष्णु आचार्यकाण्डे विष्णुपञ्जरस्तोत्रं नाम त्रयोदशोऽध्यायः जय जय श्रीविष्णु अर्पणमस्तु हरेर्नम हरेर् नम हरे